श्रीगुरुभ्यो नमः। हरिः ओं। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम्। लाभस्तेषां जयस्तेषां ततस्तेषां पराभवः येषामिन्दिवदास्यामो हृदयस्थो जनार्दनः। अपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्र्यम्बकमजामहे सुगन्धिं पुष्टिवर्धनं गुरुवारकमिव वन्दनान् मृत्योर्मुक्षीयहमामृतातुम्। तद्रुद्राय प्रचेतसे मेडुष्टमाय द्रव्यसे व्योचेम शन्तमगुं हृदे। हर हर महदेव शम्भो शङ्करः। पूर्वोक्ते वङ्गनः विशेषणं शिष्टायानां शुभतिदो श्रीमान् श्रीमतः गोत्रोद्भवस्यां गोत्रोद्भवस्यां भूपाल नामदेस्यां विजयलक्ष्मी नाम्नीं चिरुहास नामदेस्यां मणिकेश नामदेस्यां नित्या नामदेस्यां चोटो नामदेस्यां सकुटुम्बानां सबान्धवानां सकलक्षेमस्थैर्यधैर्यवीर्यविजया अभयायुरारोग्यैश्वर्या परमेश्वर परमेश्वरी महापुण्यलिंगेश्वर स्वामिनः अनुग्रह सिद्ध्यर्थं यथाशक्तिः पुण्यलिंगेश्वर स्वामिनः अर्चना पूजामहं करिष्ये। पुण्यलिंगेश्वराय नमः। शिवाय नमः। महेश्वराय नमः। शंभवे नमः। पिनाकिने नमः। शेखराय नमः। वामदेवाय नमः। विरूपाक्षाय नमः। कपर्धिन्ये नमः। नीललोहिताय नमः। शंकराय नमः। शूलपाणे नमः। कट्वांगिने नमः। विष्णुवल्लभाय नमः। शिवविष्टाय नमः। अंबिकानाथाय नमः। श्रीकंठाय नमः। भक्तवत्सलाय नमः। लिंगेश्वराय नमः। भीमेश्वराय नमः। मरलिंगेश्वराय नमः। विश्वेश्वराय नमः। कृष्णेश्वराय नमः। त्र्यंबकाधीश्वराय नमः। देवेश्वराय नमो नमः। श्रीमन्महश्री पुण्यलिंगेश्वर स्वामिये नमः। नानाविधपरिमलपत्रापुष्पपूजामहं समर्पयामि नीराजनं कृत्वा। అమ్మా నాన్న అనాథాశ్రమంలో జీవిస్తున్న 600 మంది అనాథులకు జరుగుతున్న నిత్యాన్నదానానికి మానవత్వంతో సాయమందించిన మీకు కృతజ్ఞతలు తెలుపుతూ మీరు మీ కుటుంబం ఎల్లవేళలా బాగుండాలని శ్రీ పుణ్యలింగేశ్వర స్వామిని సేవాశ్రమం వేడుకుంటుంది.